प्रणय्य देवं गौरीपुत्रं विनायकम् एकादशे सहे नित्यम् आयुष्वामात् सिद्धिः प्रथमवक्रतुण्डं च एकदन्तं तृतीयकम् तृतीयं कृष्णबिन्दाक्ष चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटनेव च षष्ठं विघ्नराजेन्द्र ऊणवन्तकाष्टकं लवमं भारचन्द्रं च एकदन्तं तृतीयकं तृतीयं कृष्णबिन्दाक्ष लम्बोदरं पयं च षष्ठं विकटनेव च षष्ठं विघ्नराजेन्द्र ऊणवन्तकाष्टकं लवमं भारचन्द्रं च दशको विनायकम् एकादशं गणपति द्वादशी तु गजानन द्वादशीता विनामानि अदद्यत् पठितर् न विद्या भयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी नवदे विद्या धनार्थी नवदे वद पुत्रार्थी नवदे पुत्र मोक्षार्थी नवदे वदे जपे गणपति सततं संपिल्मा संपरे।